रामपञ्चरत्नम्। योऽत्रावतीर्य शकलीकृतदैत्यकीर्ति योर्यं च भूसुरवरार्चितरम्यमूर्तिः तद्वर्षणोत्सुकधियां कृततृप्तिपूर्तिः सीतापतिर्जयति भूपतिचक्रवर्ती ब्राह्मी मृतेत्य विदुषामपलापमेतत् सोढुं न चार्हति मनो मम निस्सहायं वाचाम्यनुप्लवमतो भवतः सकाशा श्रुत्वा तवैव करुणार्णव नाम राम देशद्विषोऽपि भवितुं किल राष्ट्रभाषां श्रीभारते मरगिरं विहितुं करारे याचामहे नवरतं दृढसङ्गशक्तिं नूनं त्वया रघुवरेण समर्पणीया त्वद्भक्तिभावितह्यदां दुरितं द्रुतं वै दुःखं च भो यदि विनाशय सिंहलोके गोभूसुरामरगिरां दैत्येसि चेत्त्वं नूनतदा तु विपदं हरचिन्तितोऽद्य बाल्ये पिता तव वचसा निकषा मुनीशान् गत्वा रणेऽप्यवधीयेन च ताटिकाख्या निर्भत्सिताश्च जगतीतलदुष्टसङ्गा श्रीवेदवाक् प्रियतमोत वेदवाचम्।